ॐ दुर्गायै नमः ॐ शिवायै नमः ॐ महालक्ष्म्यै नमः ॐ <आम> महागौर्यै नमः ॐ चण्डिकायै नमः ॐ सर्वज्ञायै नमः ॐ सर्वलोकेश्यै नमः ॐ सर्वकर्मफलप्रदायै नमः ॐ सर्वतीर्थमय नमः ॐ पुण्याय नमः ॐ देवयोनये नमः ॐ अयोनिजायै नमः ॐ भूमिजायै नमः ॐ निर्गुणाय नमः ॐ आधारशक्त्यै नमः ॐ अनीश्वर्यै नमः ॐ निर्गुणाय नमः ॐ निरहङ्काराय नमः ॐ सर्वगर्वविमर्दिन्यै नमः ॐ सर्वलोकप्रियाय नमः ॐ वाण्यै नमः ॐ सर्वविद्याधिदेवतायै नमः ॐ पार्वत्यै नमः ॐ देवमात्रे नमः ॐ वनीषाय नमः ॐ विन्ध्यवासि नमः ॐ तेजोवत्यै नमः ॐ महामात्रे नमः ॐ कोटिसूर्यसमप्रभायै नमः ॐ देवतायै नमः ॐ वह्निरूपायै नमः ॐ सदौजसे नमः ॐ वर्णरूपिण्यै नमः ॐ गुणाश्रयायै नमः ॐ गुणमयै नमः ॐ गुणत्रयविवर्जितायै नमः ॐ कर्मज्ञानप्रदायै नमः ॐ कान्ताय नमः ॐ सर्वसंहारकारिण्यै नमः ॐ धर्मज्ञानायै नमः ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविवर्जितायै नमः ॐ कामाक्ष्यै नमः ॐ कामसंहर्त्र्यै नमः ॐ कामक्रोधविवर्जितायै नमः ॐ शाङ्कर्यै नमः ॐ शाम्भव्यै नमः ॐ शान्तायै नमः ॐ चन्द्रसूर्याग्निलोचनायै नमः ॐ सुजयायै नमः ॐ जयभूमिष्ठायै नमः ॐ जाह्नव्यै नमः ॐ जनपूजितायै नमः ॐ शास्त्रायै नमः ॐ शास्त्रमयाय नमः ॐ नित्यायै नमः ॐ शुभाय नमः ॐ चन्द्रार्धमस्तकायै नमः ॐ भारत्यै नमः ॐ भ्रामर्यै नमः ॐ कल्पायै नमः ॐ कराळ्यै नमः ॐ कृष्णपिङ्गलायै नमः ॐ ब्राह्म्यै नमः ॐ नारायण्यै नमः ॐ रौद्र्यै नमः ॐ चन्द्रामृतपरिश्रुतायै नमः ॐ ज्येष्ठायै नमः ॐ इन्दिरायै नमः ॐ महामायायै नमः ॐ जगत्सृष्ट्याधिकारिण्यै नमः ॐ ब्रह्माण्डकोटिसंस्थानाय नमः ॐ कामिन्यै नमः ॐ कमलालयायै नमः ॐ कात्यायन्यै नमः ॐ कलातीतायै नमः ॐ कालसंहारकारिण्यै नमः ॐ योगनिष्ठायै नमः ॐ योगिगम्याय नमः ॐ योगिध्येयाय नमः ॐ तपस्विन्यै नमः ॐ ज्ञानरूपायै नमः ॐ निराकारायै नमः ॐ भक्ताभीष्टफलप्रदायै नमः ॐ भूतात्मिकायै नमः ॐ भूतमात्रे नमः ॐ भूतेशायै नमः ॐ भूतधारिण्यै नमः ॐ स्वधानारीमध्यगतायै नमः ॐ षडाधारादिवर्तिन्यै नमः ॐ मोहदायै नमः ॐ अंशुभवायै नमः ॐ शुभ्रायै नमः ॐ सूक्ष्मायै नमः ॐ मात्रायै नमः ॐ निरालसायै नमः ॐ निम्नगायै नमः ॐ नीलसङ्काशाय नमः ॐ नित्यानन्दायै नमः ॐ हरायै नमः ॐ परायै नमः ॐ सर्वज्ञानप्रदायै नमः ॐ अनन्तायै नमः ॐ सत्यायै नमः ॐ दुर्लभरूपिण्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वगतायै नमः ॐ सर्वाभीष्टप्रदायिन्यै नमः